शुद्धोदकेन स्नानौ समर्पयामि स्नानानन्तरे क्षीरपञ्चामृताभिषेकं करिष्ये विष्णुया भगवानस्य सन्ध्यते श्री हनुमद्देवताभ्यो नमः क्षीरस्नानं समर्पयामि क्षीरस्नानानन्तरे धन्यो स्वामी देवता बृहस्पति प्रसूदः स्थानमन्त्रञ्च ब्रह्मसः स्थानभूति प्रधानः महेन्द्रनाय शुच्यसे देवस्य प्रथमासक्तस्य भावेन्द्रेणः उषतीर्वाग्रः तस्मात्मरण्यमर्वयस्य चयाजिन्मदाय चरमस्वादिकाय च सतधन्मने चरमस्मृत्याय जपत्याय नमक्कात्याय च नित्याय नमस्वत्याय सदश्चाय नमानाध्याय च वैशन्ताय नमक्कोत्याय च वर्षाय च नमः मेध्याय च बुद्धत्याय नमः ऐन्द्रियाय च हत्याय च नमः भात्याय च रेत्रुजाय च नमः वास्तव्याय च वास्तवाय च ॐ हर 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 नमः स्वाहाय च रुद्राय च नमस्ताय च देवाय नमः देवताय च दुर्देवताय च नमः हन्त्रिणे च हरियते च नमः वृक्षाभ्यो हरिकेशभ्यो नमस्ताय नमः शम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः तेज्याय च भोज्याय च नमः पार्याय च अपार्याय च नमः प्रतरणाय च जोत्तरणाय च नमः कार्याय च लाज्याय च नमः स्वर्गाय च हरिचाय च नमः लोक्याय च हरिचाय च नमः अवरोधस्य तेजस्वरघायो नमस्ते भगवद्विक्लक्षकाय तनयाय मणिया नुष्टस्य वासवसर्वजया जय बृहस्पतेन सहस्रसात्मका मन्यरेन्द्र मन्यभ्याता सदेव मन्यभ्याता वरुणाजातवेधा मन्यवेन्द्रे देवानश्येया माहिता मन्यताङ्गजपदरे रसस्नानान् जिज्ञरे चिन्तां सजस्नरे तस्मात्